ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायकाचार्य रूपेण नियुक्तोऽस्मि। अधुना सिद्धांत कौमुद्यां समास प्रकरणं भवतां प्रचलति। तत्र प्रथमे पाठे समास सामान्य परिचयः समाप्तः। द्वितीये पाठे अव्ययीभाव समास विषये पाठितमासीत्। अयं तृतीयः पाठः भवति। तत्र तत्पुरुष समासः अस्य पाठस्य नाम तत्पुरुष समास संबद्धानि यानि सूत्राणि वर्तन्ते तस्मिन् प्रकरणे यानि कार्याणि च उक्तानि तदधिकृत्य अयं पाठः प्रवर्तिष्यते। अस्मिन् पाठे तत्पुरुषः इति अस्य पाठस्य नाम वर्तते खलु। अतः अस्मिन् पाठे तत्पुरुष प्रकरणे यानि सूत्राणि वर्तन्ते तेषां सूत्राणां विषये विवेचनं क्रियते। अनन्तरं तत्र तत्पुरुष समासः इति संज्ञा कथमागता इति विचारः करिष्यते। तत्र द्वितीया तत्पुरुषः, तृतीया तत्पुरुषः, चतुर्थी तत्पुरुषः, पंचमी तत्पुरुषः, षष्ठी तत्पुरुषः, सप्तमी तत्पुरुष समासः इति। प्रथमार्थे तु कर्मधारय इति विशेषः इति वर्तते। तत्तावत् अन्यस्मिन् पाठे वयं पठिष्यामः। अत्र तत्पुरुष प्रकरणे एव तत्र अत्यादयः क्रान्ताद्यर्थे द्वितीयः इत्यादि नाम अतिमालः, मालाम् अतिक्रान्तः इत्यादि स्थलेषु कानिचन विशेषाणि उक्तानि। एवमेव तत्र पंचम्या स्तोकादिभ्यः इति अलुक्च विहितः। क्वचित् समासान्तादिकं नाम राजहस्य किभ्यष्टच् इत्यादि स्थलेषु एव तत्सर्वं यदत्र वर्तते तत्पुरुष प्रकरणे तस्य सर्वस्यापि यथा संक्षेपेण वक्तुं शक्यते। तद्रीत्या एवम् अहं प्रतिपादयिष्यामि। भवन्तः निधानेन शृण्वन्तु। अनया रीत्या अस्माकं पाठस्य आरम्भः जातः। अतः परम् एवं प्रतिपादयामि। तत्पुरुषः इति संज्ञा कथम् आगता। तस्य पुरुषः सः पुरुषः इति वा अर्थे तत्पुरुषः शब्दः निष्पन्नः इति केचित् वदन्ति। तस्य नाम उत्तरपदार्थस्य पुरुषः नाम प्राधान्यं। पुरुषशब्दः अत्र प्राधान्यवाची। एवञ्च तस्य उत्तरपदार्थस्य पुरुषः प्राधान्यम् इति तदर्थः। तेन उत्तरपदार्थप्राधान्यं तत्पुरुषस्य सिद्ध्यति। तत्तु प्रायिकम् इति कृत्वा तत्पुरुषः इति अधिकारे पठितत्वं हि तत्पुरुषत्वम् इति ज्ञातमेव। शेषो बहुव्रीहि इति अधिकारपर्यन्तम् अस्य सूत्रस्य अधिकारः। अयम् अधिकारः विलक्षणः। यतः अत्र बहवः विभागाः उपविभागाश्च सन्ति। यथा कर्मधारयः द्विगुः, प्रादि, उपपद इत्यादि। अस्मिन् पाठे वयं केवलं शुद्धम् उपविभागरहितं विभक्त्यन्त तत्पुरुष समासं पठामः। अनन्तरपाठेषु विभागविषये विस्तृतं चिन्तनं च करिष्यामः। शुद्धस्य तत्पुरुषस्य इत्थं विभागः भवितुमर्हति। द्वितीया तत्पुरुषः, तृतीया तत्पुरुषः, चतुर्थी तत्पुरुषः, पंचमी तत्पुरुषः, षष्ठी तत्पुरुषः, सप्तमी तत्पुरुषश्चेति। यथा अव्ययीभावसमासस्य नपुंसकलिङ्गतोक्ता वर्तते तथैव तत्पुरुषसमासस्य उत्सर्गतया उत्तरपदस्य यल्लिङ्गं तदैव समासस्यापि इति नियमः वर्तते। परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति सूत्रेण। तत्र द्वितीया तत्पुरुषसमासविषये अधुना आरम्भं कुर्मः। तत्र प्रथमं सूत्रं भवति द्वितीयाश्रितातीत पतितगतात्यस्तप्राप्तापन्नैः। पदद्वयमिदं सूत्रं। समर्थपरिभाषा अत्र उपतिष्ठते। सुप इत्यनुवर्तते। प्राक्कडारात् समासः इत्यधिकारः, तत्पुरुष इत्यधिकारः। प्रत्ययग्रहणे यस्मात् सहवितः तदादे तदन्तस्य च ग्रहणम् इति वचनात् द्वितीयाद्यन्तम् इति लभ्यते। श्रितातीत पतितगतात्यस्त प्राप्तापन्नैः सुप इत्यनयोः अन्वयः करणीयः समानविभक्तिकत्वात्। अतः सुप इत्यत्र वचनविपरिणामः करणीयः। तेन श्रितादिभिः सुबन्तैः इत्यर्थः लभ्यते। किन्तु श्रितादयः न सुबन्ताः। अतः श्रितादिशब्दानां श्रितादिप्रकृतिकेषु तत्र वृत्तिः स्वीकरणीया। तेन श्रितादिप्रकृतिकैः सुबन्तैः इत्यर्थः लभ्यते। श्रितादिशब्दान्तेन सुबन्तेन समासः इति तदन्तविधिना वक्तुम् अशक्यं। समासप्रत्ययविधौ तदन्तविधिप्रतिषेधात्। द्वितीयान्तं श्रितादिप्रकृतिकैः सुबन्तैः समस्यते सः तत्पुरुषसमासः इति सूत्रार्थः लभ्यते। अत्र उदाहरणानि कृष्णश्रितः, दुःखातीतः,
इत्यादीनि, नरकपतितः इत्यादीनि। तत्र एकत्र समासप्रक्रियां पश्यामः। कृष्णं श्रितः इति लौकिकविग्रहः अत्र द्वितीय इव कृद्योगे कर्तृकर्मणोः विहिता षष्ठी तु न भवति न लोकाव्यय इत्यादि सूत्रेण निष्ठान्तेन योगे तन्निषेधात्। कृष्ण श्रितसु इति स्थिते प्रकृतसूत्रेण समाससंज्ञायां कृत्तद्धितसमासाश्चेति सूत्रेण समासस्य प्रातिपदिकसंज्ञायां सुपोधातुप्रातिपदिको इति सूत्रेण प्रातिपदिकावयवस्य सुपः लुकी समासविधायकसूत्रे प्रथमा विभक्त्या निर्दिष्टेन द्वितीया इति पदेन वाच्यस्य कृष्ण इत्यस्य पूर्वनिपाते तस्य प्रथमा निर्दिष्टं समास उपसर्जनमिति उपसर्जनसंज्ञायाम् उपसर्जनं पूर्वम् इति सूत्रेण पूर्वप्रयोगे कृष्णश्रित इति जाते विशिष्टात् सुप्रत्यये ऋत्वे विसर्गे च कृष्णश्रित इति रूपम्। एवमेव अन्यान्यपि रूपाणि। ततः तत्र सूत्रोत्तरम् एकं वार्तिकं पठितं गम्यादीनाम् उपसंख्यानं। वार्तिकमिदं द्वितीया इति अनुवर्तते। द्वितीयान्तं गम्यादिभिः समर्थैः सह समस्यते सः तत्पुरुष इति तदर्थः। तत्र उदाहरणं भवति ग्रामं ग्रामगमी, अन्नं बुभुक्षुः अन्नबुभुक्षुः इत्यादि। स्वयं तेन, अधुना द्वितीया तत्पुरुष समासप्रकरण नाम समासस्य प्रकटः खलु वर्तते। तत्र स्वयं तेन इति अन्यदेकं सूत्रं तेन इत्यस्य तप्रत्ययान्तप्रकृतिकेन सुबन्तेन इति पूर्ववदेव अर्थः वक्तव्यः। तप्रत्ययान्तप्रकृतिकसुबन्तेन स्वमित्यव्ययं समस्यते सः तत्पुरुषः इति। अत्र पूर्वसूत्रात् द्वितीया इति अनुवर्तते इति द्वितीया इति नानुवर्तते। स्वयम् इत्यव्ययस्य कर्तरिशक्तिरिति तृतीयायाः एव उचितत्वात्। अतः एव दीक्षितेन उक्तं द्वितीयायाः अयोग्यत्वात्। स्वयंकृतः इति उदाहरणम्। अत्र स्वयंकृत इत्यनेन इत्यर्थे समासः विहितः। समासे कृते अकृते वा रूपे कोऽपि विशेषः नैव लक्ष्यते। यद्यपि तत्र समासस्य प्रयोजन जिज्ञासायां तर्हि समासस्य कः लाभः? समासे कृते अकृते च स्वयं तेन इत्यत्र नाम स्वयंकृतम् इत्येव रूपं भवति अस्य सूत्रस्य उदाहरणत्वेन। तर्हि कः विशेषः इत्युक्ते स्वयंकृतस्य अपत्यं स्वयंकृतशब्दात् तत्र अतय्य इति सूत्रेण षष्ट्यन्तात् इय प्रत्यये तद्दिदान्तत्वात् कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिकसंज्ञायां सुपोधातुप्रातिपदिको इति सूत्रेण प्रातिपदिकावयवस्य सुपः लुकी यस्येति च इति सूत्रेण अकारलोपे तद्दितेष्वचामादेः इति सूत्रेण आदिवृद्धौ स्वायंकृतिः इत्येव यथा स्यात् समासाभावे तु कृतशब्दस्यैव षष्ठ्यन्तत्वात्। ततः इ ऋकारस्य आदिवृद्धौ रपरत्वे स्वयंकार्ति इति अनिष्टं मा भूत् इति प्रयोजनम् उक्तम्। वस्तुतः अत्र सामर्थ्याभावादेव कृतशब्दात् तद्धितप्रत्ययः न भवति इति समासस्य वैयर्थ्याशङ्का तथैव अस्ति इति चेत् समासस्वरः प्रयोजनम् इति समाधानम् उक्तम्। ततः अन्यदेकं सूत्रमस्ति खट्वाक्षेपे इति। द्वितीया इति अनुवर्तते अत्रापि, तेन इत्यपि अनुवर्तते। ते तथा च क्षेप इत्यस्य निन्दा इत्यर्थः। एवञ्च द्वितीयान्तं खट्वा शब्देन समस्यते। द्वितीयान्तः तान्तेन सह समस्यते। समासेन निन्दा गम्यते चेत् सः तत्पुरुषः इत्यर्थः। खट्वा शब्दः नाम यः द्वितीयान्तः खट्वा शब्दः वर्तते सः तप्रत्ययान्तेन सह समस्यते निन्दायां गम्यमानायाम् इति समुदितार्थः फलति। यथा खट्वा रूढो जाल्मः इति। अत्र वस्तुतः अविग्रहत्वात् नित्यसमास एव अयं। यतः वाक्येन निन्दायाः अवगमनं नैव भवति। तथा च खट्वारूढः इत्युक्ते हि तस्मात् वाक्यात् निन्दायाः अनवगतायां सत्यां तत्र अस्माभिः खट्वारूढो जाल्मः असमीक्षकारी इति तत्र व्याख्यानेषु वर्तते। तस्मात् अयम् अर्थः कथञ्चिदपि वाक्यान् न लभ्यते। तस्मात् खट्वारूढः इति नित्यसमासः इति वक्तव्यम्। अत्र खट्वा आरूढसु इति प्रक्रियादशायां तु वस्तुतः तत्र वक्तव्यमेव भवति। कुतः इत्युक्ते यद्यपि अविग्रहः अयं तथापि प्रक्रिया संपादनाय भवताम् अवबोधनाय च खट्वा आरूढसु इति अलौकिकविग्रहवाक्यं प्रकृतसूत्रेण तत्र समाससंज्ञायां समासत्वात् कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिकसंज्ञायां सुपोधातुप्रातिपदिको इति प्रथमाविभक्त्या निर्दिष्टस्य खट्वा इत्यस्य प्रथमा निर्दिष्टं समास उपसर्जनम् इति सूत्रेण उपसर्जनसंज्ञायाम् उपसर्जनं पूर्वम् इति सूत्रेण पूर्वं प्रयोगे खट्वारूढ इति जाते विशिष्टात् सुप्रत्यये ऋत्वे विसर्गे इदं रूपं सिद्ध्यति। अन्यत्रापि सूत्रेषु इयं व्यवस्था द्रष्टव्या।
अधुना तृतीया तत्पुरुषसमासविषये किञ्चित् पठामः। तत्र सूत्रं भवति तृतीया तत्कृतार्थेन गुणवचनेन। चतुष्पदमिदं सूत्रं भवति। तत्कृत इति शब्दः लुप्ततृतीया विभक्त्यन्तः। अत्र वाक्यद्वयेन अन्वयः व्याख्यानात्। तथा हि अत्र महाभाष्यं योगाङ्गमिदं निर्दिश्यते सति योगाङ्गे योगविभागः करिष्यते तृतीया तत्कृतेन गुणवचनेन समस्यते ततो अर्थेन इति। गुणवचन इति शब्दः गुणविशिष्टद्रव्यवाचकः, अन्यथा गुणेन इत्येव सिद्धे वचनग्रहणस्य वैयर्थ्यं स्यात्। वचनग्रहणात् गुणोपसर्जनद्रव्यवाचिनः अनेन समासः इति सिद्धम्। एवञ्च तृतीया इति पदस्य तृतीयान्तं पदमित्यर्थः। तत्कृतः इति शब्दः तेन कृतः इत्यर्थे समासेन निष्पन्नः। तत्शब्देन तृतीयान्तार्थः परामर्श्यते। ततश्च तृतीयान्तार्थकृतः यः गुणः तद्वाचिना सह समस्यते इत्येकं वाक्यम्। अर्थशब्देन च तृतीयान्तं समस्यते इति द्वितीयं वाक्यं फलति। अत्र उदाहरणं भवति तृतीया तत्कृतार्थेन गुणवचनेन इति सूत्रस्य शङ्कुलाखण्डः, धान्यार्थः इत्यादि। शङ्कुलाखण्डः, शङ्कुलयाखण्डः, शङ्कुलाखण्डः इत्यत्र तृतीयान्तार्थेन शङ्कुलारूपेण करणेन कृतः यः खण्डः तद्वान् खण्डनक्रियावान् समस्यते। अत्र खण्डशब्दात् मत्वर्थीयः अर्श आद्यच् प्रत्ययः कृतः तेन खण्डः इत्यस्य शब्दस्य खण्डनक्रियावान् इत्यर्थः लभ्यते। एवमेव धान्यार्थः इत्यत्र अर्थशब्देन सह तृतीयान्तस्य समासः विधीयते अनेन सूत्रेण। तत्कृत इति पदं किमर्थं? तृतीया तत्कृतार्थेन गुणवचनेन तत्कृत इति पदं यद्वर्तते सूत्रे तस्य अधुना सार्थक्यमुच्यते। तत्कृत इति पदाभावे तृतीयान्तं समर्थेन गुणवचनेन सह समस्यते इत्येव अर्थः स्यात्। ततः अक्ष्णाकाणः इत्यादावपि समासः स्यात्। तद्वारणाय तत्कृतेति पदं न हि अक्ष्णा तृतीयान्तार्थेन काणत्वं किन्तु रोगादिना इत्यतः न दोषः। अर्थशब्दस्यापि अनेनैव समासविधानात् पूर्वसदृशसमोनार्थकलह निपुणमिश्रलक्षणैः इति अनन्तरसूत्रे अर्थग्रहणं न करणीयमिति लाघवमप्यस्ति। एतदुत्तरं तृतीया तत्पुरुषसमासे अन्यत् सूत्रं भवति कर्तृकरणे कृताबहुलम्। कर्ता च करणञ्च अनयोः समाहार इत्यर्थे कर्तृकरणम् इति समासः। तस्मिन् कर्तृकरणे अत्र तृतीया इत्यनुवर्तते। कृता इति पदस्य कृदन्तमर्थः। कर्तरि करणे च या तृतीया विभक्तिः सा कृदन्तेन समस्यते सः तत्पुरुषः इत्यर्थः। अत्र कृदन्तेन तत्प्रत्ययान्त एव स्वीक्रियते, अन्यः न स्वीक्रियते। बहुलग्रहणात् अन्येषां विषये समासस्य अप्रवृत्तिरेव। तदुक्तं बहुलग्रहणं सर्वोपाधिव्यभिचारार्थमिति। तस्य अयमर्थः बहुलग्रहणादेव कर्तरीकरणे च या तृतीया तदन्तमपि बहुलग्रहणात् क्वचिन्न समस्यते यथा दात्रेण लूनवान् इत्यादौ। क्वचिद् विभक्त्यन्तरमपि समस्यते बहुलग्रहणादेव यथा पादहारकः इति उदाहरणम्। अत्र पादाभ्यां ह्रीयते इति अपादाने पंचमी। एवं विध व्यभिचारः बहुलग्रहणात् अंगीक्रियते। उदाहरणं भवति नखै भिन्नः नखभिन्नः। कृद्ग्रहणे गतिकारक पूर्वस्यापि ग्रहणं भवति इति नियमात् नखै निर्भिन्नः इत्यत्रापि नख निर्भिन्नः इति समासः सिद्ध्यति। अन्यत् सूत्रं भवति अत्र कृत्यैः अधिकार्थवचने इति। पदद्वयं सूत्रमिदं। समासेन अधिकार्थवचने वक्तव्ये तृतीयान्तं कृत्यप्रत्ययान्तैः सह समस्यते। स्तुतिनिन्दा फलकम् अर्थवादवचनम् अधिकार्थवचनम् इत्युच्यते। यदा वातच्छेद्यं तृणं काकपेया नदी इति। वातेन छेत्तुं योग्यं तृणमिति कोमलत्वेन स्तुतिः दुर्बलत्वेन निन्दा। यथा व्याजस्तुतिः इति अलङ्कारे भवद्भिः ज्ञायते खलु। व्याजस्तुति इत्युक्ते व्याजेन स्तुति इत्युक्ते कदाचित् निन्दापि अवगम्यते स्तुतिरपि अवगम्यते। तस्मात् वातच्छेद्यं तृणमित्युक्ते कोमलत्वेन तु स्तुतिः क्रियते, नाम अतीव कोमलमिदं तृणमस्ति। यदा तु निन्दा क्रियते तदानीं तु दुर्बलम् अस्ति इदं तृणम् इति निन्दा। एवमेव काकपेया नदी। काकपेया नदी इत्युक्ते काकेनापि सुलभतया तत्र तीरे स्थित्वा पातुं शक्यते इति तत्र स्तुतिः वक्तुं शक्या। अथवा यदा निन्दा कर्तव्या तदानीं तावत् काकपेया नदी इत्युक्ते तत्र जलपरिमाणम् अतीव न्यूनमस्ति इति कृत्वा काकपेया नदी इत्यत्र स्तुतिः निन्दा उभयमपि गम्यते। तदेव अधिकार्थवचनम् इत्यस्य अभिप्रायः। काकेन पातुं योग्या इत्यर्थः। पूर्णाम्भस्त्वेन स्तुतिः अल्पाम्भस्त्वेन निन्दा इति समासार्थः। उभयत्रापि अर्हार्थे
कृत्यप्रत्ययो इति ज्ञातव्यम्। एवमेव अन्येन व्यञ्जनं भक्ष्येण मिश्रीकरणम् इत्यादि सूत्रैः समासविधानात् वस्तुतः सामर्थ्याभावेपि अंतरभूत तत्तत् क्रिया द्वारा सामर्थ्यम् अंगीक्रियते व्याख्यानात् इति तत्र विशेषः वर्तते। तस्मात् अन्येन व्यञ्जनं भक्ष्येण मिश्रीकरणम् इत्यादि सूत्रेषु तत्र सामर्थ्यम् अंगीकृत्य समासविधानं कृतम्। चतुर्थी तत्पुरुष समासः। चतुर्थी तदर्थार्थ बलिहित सुखरक्षितैः इति सूत्रेण तत्र समासः विधीयते। चतुर्थी तत्पुरुष समासः पदद्वयं सूत्रमिदं भवति। समर्थ परिभाषा अत्र उपतिष्ठते एव। प्रत्ययग्रहणे अस्मात् सहवीतः तदादे तदन्तस्य ग्रहणमिति वचनात् चतुर्थी इत्यस्य चतुर्थ्यन्तम् इत्यर्थलाभः। चतुर्थ्यन्तं तदर्थः अर्थ बलि हित सुख रक्षित शब्दैः समर्थैः सह वा समस्यते। नाम चतुर्थ्यन्तं यत् पदमस्ति तस्य तदर्थ अर्थ बलि हित सुख रक्षित शब्दैः सह नाम समर्थैः सह समासः भवति। स च तत्पुरुषः इति अर्थः लब्धः सूत्रात्। तदर्थ शब्देन तत्र तत्शब्देन पूर्वपरामर्शः क्रियते, तेन चतुर्थ्यन्तार्थः लब्धः। तस्मै चतुर्थ्यन्तार्थाय इदं तदर्थं तस्मिन् तदर्थे चतुर्थ्यन्त वाच्य प्रयोजनकं यत् तस्मिन् अर्थे वर्तमानेन सह चतुर्थ्यन्तं पदं समस्यते। चतुर्थ्यन्त्यस्य अर्थशब्देन समासः बलिहित सुखरक्षित शब्दैश्चापि समासः अनेन विधीयते। तदर्थे समासः इति यदुक्तं तत् प्रकृति विकृत भाव विषये एव न तु अन्यत्र। तेन तदर्थेन तावत् प्रकृति विकृति भावः लक्ष्यते इति मूले उक्तमस्ति। तत्र तदर्थ सामान्ये अयं समासः स्यात् तर्हि भूतेभ्यः बलि इत्यादौ बलेः भूतरक्षणार्थतया गवे हितम् इत्यादौ हितस्य गवार्थतया च तदर्थ इत्येव समाससिद्धे बलिहित सुखरक्षित पदग्रहणं व्यर्थं स्यात्। अश्वघास इत्यादौ तु घासस्य अश्वार्थतया तत्र तदर्थत्वेपि समासः इति न चिन्तनीयं। तत्र षष्ठीसमासः उक्तः, अतः भाष्ये एव तथा उक्तत्वात्। एवं तदर्थशब्देन प्रकृतिविकृतिभाव एव अङ्गीक्रियते। तस्मात् रन्धनाय स्थाली इत्यादौ प्रकृतिविकृतिभावरूप तादर्थ्याभावात् समासः वार्यते इति प्रयोजनम्। अत्र उदाहरणं भवति यूपायदारु। तत्र यूपायदारु यूपदारु इत्यत्र पूर्ववत् समासप्रक्रिया ज्ञातव्या। तत्र दारु इति वर्तते, तेनैव यूपः निर्मीयते इति प्रकृतिविकृतिभावः तत्र स्वतः ज्ञायते भवद्भिः। स्पष्टमेव तद् अर्थशब्देन उक्तः चतुर्थीसमासः नित्यः भवति, विशेषलिङ्गता च तत्र भवति इति वार्तिककाराणाम् अभिप्रायः। द्विजाय अयं द्विजाय इयं द्विजाय इदम् इत्याद्यर्थेषु द्विजार्थः सूपः द्विजार्था यवागुः द्विजार्थं पयः इति एतानि रूपाणि सिद्ध्यन्ति। एवमेव भूतबलिः गोहितं गोरक्षितम् इत्यादि उदाहरणानि बलिहितसुखरक्षितैः इति यानि पदानि उक्तानि तेषां भवन्ति। अतः परं पंचमी समासः उच्यते, नाम पंचमी तत्पुरुषसमासः। तत्र पंचमी भयेन इति सूत्रेण पंचमी तत्पुरुषः समासः उक्तः। तत्र प्रथमं सूत्रमिदं भवति। द्विपदमिदं सूत्रं पंचमी इति शब्देन पंचम्यन्तम् इत्युच्यते। प्रत्ययग्रहणे तदन्ताग्राह्या इति परिभाषया भयशब्देन सुबन्तेन समस्यते, स च तत्पुरुषः इत्यर्थः। चोरभयम् इत्याद्युदाहरणं। चोराद्भयं चोरभयं, तत्र चोरादिति पंचम्यन्तं भयम् इति सुबन्तं वर्तते। एवञ्च चोरादिति पंचम्यन्तं सुबन्तं भयमिति समर्थेन सुबन्तेन समस्यते, चोरभयम् इति समासः सिद्ध्यति। अत्र वार्तिककारः कथयति भयशब्देन मात्रेण समासः अयं नास्ति, अपितु भीत भीतिभिः इत्यादिभिरपि भवति। तस्मात् तैः किम् उक्तं तत्र भीत भीतिभिः इति वक्तव्यम् इति वार्तिककाराणाम् अभिप्रायः। तेन व्रकभीतिः व्रकभीतः व्रकभीः इत्याद्युदाहरणानि अपि संगतानि भवन्ति, तत्रापि समासः सिद्ध्यति। एवमेव अपेतापोढमुक्तपतित आपत्रस्तैः अल्पशः इति सूत्रेणापि अपेत अपोढ मुक्त पतित अपत्रस्त शब्दैः सह पंचम्यन्त्यस्य तत्पुरुषसमासः विहितः। सुखापेतः कल्पनापोढः चक्रमुक्तः स्वर्गपतितः इत्याद्युदाहरणानि। ततः अन्यत् सूत्रमस्ति पंचमी तत्पुरुषसमासे स्तोकान्तिक दूरार्थ कृच्छ्राणिक्तेन इति। पंचमी भयेन इति सूत्रात् तत्र पंचमी इत्यनुवर्तते। तत्र स्तोकान्तिके इत्यादि पदस्य
विशेषितं भवति। अत्र स्तोकञ्च अन्तिकञ्च दूरञ्च इत्यर्थे द्वन्द्वे कृते स्तोकान्तिकदूराणि इति। स्तोकान्तिकदूराणि अर्थः येषामित्यर्थे बहुव्रीहौ कृते स्तोकान्तिकदूरार्था इति। ते च कृच्छ्रञ्च इति पुनः द्वन्द्वे स्तोकान्तिकदूरार्थकृच्छ्राणि इति भवन्ति। स्तोकार्थः अन्तिकार्थः दूरार्थकः कृच्छ्रशब्दैः पञ्चम्यन्तशब्दैः सह तान्तस्य समासः अनेन सूत्रेण विधीयते। स्तोकान्मुक्तः दूरादागतः इत्यादीनि। अत्र समासे स्तोकादिभ्यः परस्याः पञ्चम्याः अलौकिकविग्रहवाक्ये नाम प्रक्रियासमये एव प्राप्तः यः सुब्लुक् वर्तते सः वार्यते। विशेषतः तत्र इदं ज्ञातव्यं पञ्चम्याः स्तोकादिभ्यः इति सूत्रेण अलुग् विधीयते। अत्र तस्मात् स्तोकान्मुक्तः इत्यादि रूपाणि सिद्ध्यन्ति। षष्ठी तत्पुरुषसमासः सूत्रं च वर्तते षष्ठी इति। अत्र सुपा इत्यनुवर्तते, तस्मात् षष्ठ्यन्तं सुबन्तेन सह समस्यते इत्यर्थः भवति। सुबन्तेन नाम समर्थेन। सुबन्तेन कुतः इत्युक्ते समर्थपदविधि इति परिभाषया तत्र सामर्थ्यम् इति सर्वत्र उपतिष्ठते। अतः अत्र उदाहरणं भवति प्रसिद्धमेव राजपुरुष इत्यादि। राजपुरुष इत्यत्र राजन शब्दोत्तर षष्ठी वर्तते, अनन्तरं पुरुषपदोत्तर प्रथमा च वर्तते। अलौकिकविग्रहवाक्योऽयं राजन्स् पुरुषसु। एवञ्च राज्ञः पुरुषः इति विग्रहवाक्ये तत्र राज्ञः इति षष्ठ्यन्तस्य पुरुष इति सुबन्तेन सह समासः विधीयते षष्ठी इति सूत्रेण। ततः याजकादिभिश्च इति सूत्रमेकमस्ति। याजकादिभिः पदैः षष्ठ्यन्तं समस्यते इति। एतत् सूत्राभावेपि पूर्वसूत्रेणैव समासस्य सिद्धत्वात् किमर्थमिदं सूत्रमिति चेत् न निर्धारणे इति वक्ष्यमाणसूत्रेण तत्र षष्ठी निषिध्यमाना नाम षष्ठीसमासः निषिध्यते। तस्य अत्र प्रतिप्रसवः क्रियते। कृद्योगा च षष्ठी समस्यते इति वचनं नाम वार्तिकं वर्तते इत्यत्र युग्मप्रवचन इत्यादि तत्र उदाहरणं वर्तते। अधुना यथा प्रसङ्गः आगतः वर्तते नाम याजकादिभिः इति सूत्रे न निर्धारणे इति निषेधः भवति इति कृत्वा अधुना षष्ठीसमासनिषेधं परिशीलयामः। निर्धारणे अर्थे विद्यमानेन षष्ठ्यन्तं न समस्यते नृणां द्विजः श्रेष्ठः इत्यादि स्थलेषु। एवमेव प्रतिपदविधाना षष्ठी च न समस्यते सर्पिष ज्ञानम् इत्यादि स्थलेषु। तत् प्रतिपदविधानं नाम किं? पदं पदं प्रति इत्यर्थे वीप्सायाम् अव्ययीभावे कृते प्रतिपदमिति पदं प्रतिपदं विधानं यस्या सा प्रतिपदविधाना। षष्ठीशेषे इति सूत्रात् परं या षष्ठी विहिता सा सर्वापि षष्ठी इति वक्तुं शक्यते। प्रायः कर्तृकर्मणो कृति इति सूत्रपर्यन्तं मध्ये या षष्ठी विहिता सा सर्वापि प्रतिपदविधानैव अयं नाम तत्र अयं निषेधः प्रवर्तते। प्रतिपदविधाना षष्ठी न समस्यते इति। अन्यच्च सूत्रं वर्तते अत्र पूरणगुणसुहितार्थ सदव्येतव्य समानाधिकरणेन। पूरणगुणसुहितार्थ सत् अव्यय तव्य समानाधिकरणेन इति सूत्रस्वरूपं। तत्र षष्ठीसमासनिषेधाय एव इदमपि सूत्रम् आरब्धं। पूर्णे अर्थे यः प्रत्ययः तदन्तं यत्पदं तेन सह षष्ठी तत्पुरुषः न भवति यथा सतां षष्ठः। अत्र षण्णां पूर्णः इत्यर्थे डत् प्रत्ययः वर्तते। गुणे अर्थे विद्यमानेन शब्देन सह समासो न भवति। उदाहरणं भवति काकस्य कार्ष्ण्यम् इत्यादि स्थलेषु। अत्र कृष्णशब्दात् गुणवचनब्राह्मणः दिव्य इति सूत्रेण शयि प्रत्ययः विहितः। गुणशब्दानां विषये यः षष्ठी निषेधः सः क्वचिन्न भवति तदशिष्यं संज्ञाप्रमाणत्वात् इत्यादि पाणिनिनिर्देशात्। अत्र संज्ञायाः प्रमाणत्वात् इत्यर्थेन षष्ठीसमासः कृतः। प्रमाणत्वस्य च गुणत्वात् अत्र प्रकृतसूत्रेण षष्ठी तत्पुरुषनिषेधेपि उक्तेपि पाणिनिना तथा निर्देशः कृतः इति हेतोः तत्र षष्ठीसमासः साधुः इति वक्तव्यम्। अनन्तरं सुहितार्थविषये उच्यते। सुहितार्थैः तृप्त्यर्थकशब्दविषयेपि षष्ठीसमासः न भवति यथा फलानां सुहिताः फलानां तृप्ताः इति इत्यादिकं तत्र वाक्यमेव भवति। एवमेव सत् सत् इति संज्ञा तावत् तौ सत् इति सूत्रेण विहिता। तौ सत् इति सूत्रेण या संज्ञा विहिता सा च संज्ञा लटशत्रुशान चाव प्रथमा समानाधिकरणे इति सूत्रेण विधीयमानयोः शत्रुशानचोः क्रियते। एवञ्च तौ सत् इति सूत्रात् सशब्दस्य शत्रुशान च प्रत्ययो लक्ष्यते। तदन्तैः सह षष्ठ्यन्तस्य समासः न भवति। ब्राह्मणस्य कुर्वण कुर्वाणो वा किङ्करः इति शेषः। एवम् अव्ययम् अव्यय नाम अव्ययेन सह षष्ठ्यन्तस्य निषेधः भवति नाम षष्ठीसमासस्य निषेधः क्रियते यथा ब्राह्मणस्य कृत्वा। अत्र
कृदन्तम् अव्ययमेव गृह्यते न तु सर्वमपि। सूत्रे अव्ययशब्दात् पूर्वं सत् इति कृदन्तस्य निषेधस्य विषयत्वम् अनन्तरस्य अपि तव्य इत्यस्य कृतप्रत्ययस्यैव निषेधविषयत्वम् इति कृत्वा पूर्वोत्तरयोः कृद्विषयोरेव षष्ठी तत्पुरुषनिषेधः उक्तः इत्यतः अत्र अव्ययशब्देनापि कृदन्तम् अव्ययमेव गृह्यते। तव्यप्रत्ययान्तेन सह षष्ठ्यन्तस्य न समासः यथा ब्राह्मणस्य कर्तव्यम्। अत्र तव्यतव्यानीयरः इति सूत्रेण तव्यतव्यानीयर इति प्रत्ययाः धातुसामान्यात् विहिताः। तव्यप्रत्ययोः कृतयोः रूपम् अर्थश्च समानो यथा कर्तव्यं कर्तव्यमिति। अथापि षष्ठीसमासनिषेधः तव्यप्रत्ययस्यैव तव्यत् प्रत्ययान्तस्य तु समासः भवत्येव। यथा ब्राह्मणकर्तव्यम् इत्यत्र तव्यत् प्रत्ययकृते समासः उक्तः। तत्र कथं ज्ञायते नाम भेदः इत्युक्ते स्वरे भेदः। एकत्र तित्स्वरः भवति नाम तव्यत् इत्यत्र, अन्यत्र न भवति इति तत्र स्वरविशेषः प्रयोजनम्। एवमेव समानाधिकरणसमासः। समानाधिकरणेन षष्ठ्यन्तं न समस्यते यथा तक्षकस्य सर्पस्य। अत्र विशेषणं विशेष्येण बहुलम् इति सूत्रेणापि विशेषणविशेष्ययोः विहितोऽपि समासः न भवति बहुलग्रहणात्। ततः सूत्रं भवति तेन च पूजायां। पूजार्थे विहितेन तान्तेन सह षष्ठ्यन्तस्य न समासः। तथा हि मतिबुद्धिपूजार्थेभ्यश्च इति सूत्रेण वर्तमाने अर्थे पूजार्थकेभ्य धातुभ्यः तप्रत्ययः विहितः। राज्ञां मतः बुद्धः पूजितो वा इति अत्र न समासः। यत्र तप्रत्ययस्य पूजार्थकता नास्ति किन्तु भूतकालाद्यर्थकत्वमेव तदा तु समासः भवत्येव यदा राजपूजितः इत्यादि। अत्र तृतीया तत्पुरुषः कर्तृकरणे कर्ता बहुलम् इति सूत्रात् अधिकरणवाचिना च इति अन्यदेकं सूत्रं। तत्र अधिकरणवाचिना च इति सूत्रे तेन च पूजायाम् इति पूर्वसूत्रात् तेन इति अनुवर्तते नाम तप्रत्ययान्तेन। अधिकरणवाचकेन तान्तेन तप्रत्ययान्तेन सह षष्ठ्यन्तस्य न समासः। तथा हि तोधिकरणे ध्रुव्यगति प्रत्यवसानार्थेभ्य इति सूत्रेण अधिकरणे अर्थे स्थिरगति भक्षणार्थेषु विद्यमानेभ्यः तप्रत्ययः विहितः। तदन्तेन षष्ठ्या समासो न भवति यथा येषाम् आसितम् इत्यादि स्थलेषु। एवमेव कर्मणि च इति अन्यदेकं सूत्रं भवति। अत्र तेन इति न सम्बध्यते। उभयप्राप्तौ कर्मणि इति सूत्रेण या षष्ठी विहिता सा न समस्यते। तथा हि कर्तृकर्मणोः कृति इति सूत्रेण कृदन्तेन योगे कर्तृकर्मणोः षष्ठी विहिता। उभयप्राप्तौ कर्मणि इति सूत्रेण यत्र उभयोः समकालमेव कर्तृकर्मणोः कृद्योगः भवति तत्र कर्मणः एव षष्ठी न तु कर्तुः इति नियमः कृतः। यथा तत्र उक्तमस्ति आश्चर्यं गवां दोहो अगोपेन। अत्र दोहनक्रियायां कर्ता गोपः गौः कर्म इति कृदन्तक्रियानिरूपित कर्तृकर्मणोः षष्ठी प्राप्ता। किन्तु कर्मण्येव इति नियमात् गोशब्दात् एव षष्ठी भवति। अतः अत्र न समासः। एवं नियमकरणे प्रमाणञ्च भवति अनन्तरसूत्रमेव। तथा हि अपां सृष्टा इत्यत्र कर्तृकर्मणो कृतिः इति सूत्रेण कर्मणः षष्ठी विभक्ति विहिता। यदि तस्याः अपि अनेन सूत्रेण निषेधः स्यात् तर्हि तृजकाभ्यां कर्तरि इति सूत्रेण निषेधविधानमेव व्यर्थं स्यात्। एवमेव अत्र चकारस्यापि तदैव प्रयोजनं। कर्मणि च इति सूत्रे चकारः वर्तते तस्यापि इदमेव प्रयोजनं। नाम तस्य कर्मणि इत्युच्चार्य कर्मणि च इत्यनेन कर्मणि इत्युच्चार्य या षष्ठी विहिता तस्याः निषेधः इति व्याख्यानात्। एवं व्याख्यानेन नियमसूत्राणां विधिमुखेन प्रवृत्तिरिति तत्र कर्तृकर्मणो कृतिः इति सूत्रेण या षष्ठी विहिता तस्यास्तु न निषेधः। तृजकाभ्यां कर्तरि इति सूत्रेण निषेधविधानमेव व्यर्थं स्यादिति कृत्वा अधुना तृजकाभ्यां कर्तरि इति सूत्रस्य विषये कथ्यते। कर्तृर्थक त्रजन्त अकप्रत्ययान्तयोः षष्ठ्यन्तेन न समासः। अपां सृष्टा ओदनस्य पाचकः इत्यादि उदाहरणं तत्र द्रष्टव्यम्। अनन्तरं कर्तरि च इति सूत्रमस्ति। कर्तरी या षष्ठी तस्याः अक्प्रत्ययान्तेन सह न समासः। भवतः शायिका इत्यादि उदाहरणानि अकप्रत्ययान्तस्य पूर्वसूत्रेण यः निषेधः उक्तः सः अत्र न भवति। पूर्वसूत्रे कर्तृर्थक अकप्रत्यय विषये निषेधः उक्तः। अत्र तु धात्वर्थ निर्देशेण नुल् प्रत्ययः कृतः वर्तते तस्य अक इति आदेशः भवति खलु तद्विषये अत्र उच्यते। एवञ्च अस्य निषेधस्य प्रायिकत्वमेव तदर्थमेव सूत्रमुक्तं। नित्यं क्रीडाजीविकयोः
समासेन संज्ञार्थे उच्यमाने अक्प्रत्ययानां षष्ट्यन्तेन समासः नित्यः भवति इत्यादि रीत्या। सप्तमी तत्पुरुष समासः। सप्तमी तत्पुरुष समासे सूत्रं भवति प्रथमं सप्तमी शोण्डैः। सप्तमी इत्यनेन सप्तम्यन्तम् उच्यते। शोण्डैः नाम शोण्डादिभिः समर्थैः समस्यते सप्तम्यन्तम् इत्यर्थः लभ्यते। स च तत्पुरुषः भवति यथा अक्षेषु शोण्डः कुशलः निपुणः इत्यर्थः। अक्षशौण्डः अक्षक्रीडायां निपुणः इति। ईश्वराधीनः अत्र शोण्डादिगणे अधिशब्दः पठ्यते। तत्र समर्थेन ईश्वरशब्देन सह समासः। ईश्वरे अधि इति विग्रहः, अलौकिकविग्रहस्तु ईश्वरञ्ञि अधि इति। प्रकृतसूत्रेण समाससंज्ञायां ततः प्रातिपदिकसंज्ञायां सुपः लुकि ईश्वर अधि इति जाते सवर्णदीर्घे ईश्वराधिशब्दात् अषडक्ष अशितङ्गुल इत्यादि सूत्रेण अद्युत्तरपदत्वात् खप् प्रत्यये कृते आयनीयः फटकजगां प्रत्ययादीनामिति सूत्रेण खस्य स्थाने अनेन सूत्रेण ईनादेशे ततः अकारस्य लोपे भत्वात् ईश्वराधीनः विभक्तिकार्यादिकं भूत्वा ईश्वराधीनः इति रूपं सिद्ध्यति। अन्यत् सूत्रं भवति सप्तमी तत्पुरुषे सिद्ध शुष्क पक्वबन्धैश्च इति। सिद्धः शुष्कः पक्वः बन्ध इति एते शब्दाः सन्ति। तत्र सिद्ध शुष्क पक्वबन्ध शब्दैः सह समर्थस्य सप्तम्यन्तस्य समासः भवति। साकांक्षे सिद्धः साकांक्ष सिद्धः इत्यादि उदाहरणम्। एवमेव ध्वांशेण शेपे, शेपो नाम निन्दा। एवं शेपो नाम निन्दा इत्युक्ते निन्दायामर्थे गम्यमाने ध्वांशशब्देन सह सप्तम्यन्तस्य समासः। तीर्थे ध्वांश इव इति विग्रहः। यथा काकः कुत्रापि चिरन्न तिष्ठति तथैव अयमपि चिरं गुरुकुले न तिष्ठति इति निन्दा। अत्र तीर्थध्वांश इति उदाहरणं। तेन तथा निन्दा गम्यते। ध्वांशो नाम काकः इति। अन्यत् सूत्रं वर्तते क्षेपे इति। सप्तम्यन्तं पदं तत्प्रत्ययान्तेन समस्यते निन्दायाम्। अवतप्ते नकुलस्थितम् इत्यादि उदाहरणं। स्थितम् इति भावार्थे तत्प्रत्ययान्त शब्दः वर्तते। नकुलेन स्थितम् इत्यत्र कर्तृकरणे कृता बहुलमिति तृतीया तत्पुरुष समासः इत्यर्थः। तस्यापि कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणमिति नियमात् कारकपूर्वकत्वेन तत्प्रत्ययान्तत्वात् तेन सह अवतप्ते इति सप्तम्यन्त शब्दस्य समासः। यथा अवतप्तप्रदेशे नकुलाः चिरन्न तिष्ठन्ति तथा कार्याणि आरभ्य समाप्तिम् अकृत्वा इतस्ततः धावनं कुर्वन्ति तेषां कृते अयं प्रयोगः निन्दायां क्रियते। एवमेव पात्रे समितादयः एते सप्तमी तत्पुरुषा नाम तत्पुरुष समासाः निपात्यन्ते पाणिनिना। सिद्धवत् कृत्वैव नाम प्रक्रियां सिद्धवत् कृत्वैव उच्चार्यन्ते पात्रे समितादयः। पात्रे समिता इत्यनेन कथम् इत्युक्ते निन्दा गम्यते। भोजनसमये सङ्गताः। यदा भोजनस्य समयः भवति तस्मिन् समये सङ्गताः भवन्ति। कार्ये उच्यमाने सति तु पलायन्ते ततः। एवञ्च भोजनकाले एव ते उपतिष्ठन्ते, अन्यस्मिन् काले तु न इति। एतादृशरीत्या तथैव गेहेशूरः इति शब्दः वर्तते। गेहेशूरः इत्युक्ते शौर्यस्य अभावेपि गृहे एव यः शौर्यं प्रदर्शयति तादृशम् उद्दिश्य निन्दा एव अत्र गम्यते। एवमेव गेहे नर्दी इत्युक्ते गेहे एव गर्जति सिंहवत् न तु युद्धादौ इत्यादि रीत्या तत्र निन्दा गम्यते। एतावता तत्पुरुष प्रकरण सूत्राणि अधिकृत्य तत्पुरुष समासः इति नामकं पाठम् अहं यत् पाठितवान् तस्य सर्वस्यापि सारांशम् अधुना कथयिष्यामि। अयम् अत्र पाठस्य सारः वर्तते। स्थालिपुलाकन्यायेन सर्वं कथयामि, तेन भवतां विषयस्य दृढीकरणं भवतु इति। तत्पुरुषप्रकरणस्य नाम तत्पुरुषसमास इति पाठस्य आरम्भात् प्राक् पूर्वपाठे आलोचिताः केचन विषयाः अस्माभिः उक्ताः। नाम अव्ययीभावप्रकरणे समास संबद्धानि समास सामान्यम् अधिकृत्य कानिचन कार्याणि उक्तानि। तत्र अव्ययीभावसमासस्य कानिचन उदाहरणानि भवन्ति। तत्र समर्थपदविधि इति सूत्रं विशिष्य व्याख्यातम्। एवमेव केवलसमासविषयकं सहसुपा इति सूत्रं व्याख्यातम्। इवेन समासः विभक्तिलोपस्य इति वार्तिकमपि केवलसमाससम्बद्धमेव इति तदपि उक्त्वा ततः तत्पुरुषप्रकरणस्य अस्माभिः आरम्भः कृतः। तत्र तत्पुरुषप्रकरणे तस्य पुरुषः तत्पुरुषः सः पुरुषः इति नाम तस्य पुरुषः इत्यादि रीत्या अस्माभिः तत्र व्युत्पत्तिरपि उक्ता। नाम तस्य उत्तरपदार्थस्य पुरुषशब्दः अत्र प्राधान्यवाची। एवञ्च तस्य उत्तरपदार्थस्य
पुरुषः नाम प्राधान्यं यत्र वर्तते सः इति प्रायोवादे यद् लक्षणम् अस्माभिः उक्तं तदधिकृत्य तत्पुरुषैः संज्ञा कृता वस्तुतः, परन्तु वस्तुतः परिशील्यमाने भाष्यसिद्धान्तरीत्या तत्पुरुष अधिकारे नाम तत्पुरुषः इत्यधिकारे यानि सूत्राणि पठितानि तानि तत्र अन्तर्भवन्ति, नाम तत्पुरुष संज्ञकानि भवन्ति इति। एतत् सर्वं निरूप्य तत्पुरुष समासस्य भेदाः कथिताः। तत्र द्वितीया तत्पुरुषः, तृतीया तत्पुरुषः, चतुर्थी तत्पुरुषः, पंचमी तत्पुरुषः, षष्ठी तत्पुरुषः, सप्तमी तत्पुरुषश्च। तत्र प्रत्येकम् उदाहरणम् एकैकं कथयामि संक्षेपेण। द्वितीया तत्पुरुषे तावत् द्वितीयाश्रितातीत इत्यादि सूत्रेण तत्र कृष्णं श्रितः इत्यादि स्थलेषु समासः विहितः। तृतीया तत्कृतार्थेन गुणवचनेन शङ्कुलया खण्डः इत्यादि रीत्या तत् शङ्कुलाखण्डः इति उदाहरणं तत्र भवति। तृतीया तत्कृतार्थेन गुणवचनेन इति सूत्रस्य उदाहरणं भवति इदं, तत्र तृतीया समासः उक्तः। एवमेव चतुर्थी तदर्थर्थ बलिहित सुखरक्षितैः इति सूत्रेण चतुर्थी समासः विहितः। तत्र तदर्थेन प्रकृतिविकृतिभावः एव स्वीकर्तव्यः, तेन यूपाय दारु इत्यादिकं सिद्ध्यति, रन्धनाय स्थाली इत्यादिकं तु न सिद्ध्यति। अश्वाय घासः अश्वघासः इति तावत् न रूपं भवति, अपितु अश्वस्य घास इत्येव तत्र सम्बन्धसामान्य षष्ठी उक्ता, तच्च भाष्ये एव समाहितं तत्सर्वम्। एवं चतुर्थी समास विषये उक्त्वा ततः अस्माभिः तदनन्तरं पंचमी समास विषये यम चोराद्भयं चोरभयम् इति उदाहरणं तत्र दृष्टं। तत्र पंचमी भयेन इति सूत्रेण चोराद्भयं चोरभयम् इति उदाहरणं सिद्ध्यति। तत्र वार्तिककाराणाम् अयम् अभिप्रायः यत् भयशब्देनैव केवलं तत्र समासः न भवति पंचम्यन्तस्य, अपितु भीः भीतिः भयम् इति एतत् सर्वं नाम भीतिः वाच्यम् इति वार्तिकेन तावत् भयशब्दं विहाय भयवाचकानि यानि पदानि वर्तन्ते तैः साकमपि तत्र समासः सिद्ध्यति। ततः पंचम्या स्तोकादिभ्यः इति क्वचित् तावत् अलुक् अपि विहितः। तत्र स्तोकान्मुक्तः इत्यादि स्थलेषु तत्र स्तोकान्मुक्तः इत्यत्र पंचम्याः लुग् न भवति समास प्रक्रियायां। तदर्थं सूत्रं तत्र पंचम्या स्तोकादिभ्यः इति वर्तते, सः तत्तावत् विशेषकार्यं भवति मध्ये, तदपि उपन्यस्तं। ततः षष्ठी तत्पुरुष समास से उदाहरणम् उक्तं राज्ञः पुरुषः, तत्र सूत्रं भवति षष्ठी इति। षष्ठी इत्युक्ते षष्ट्यन्तं समर्थेन सुबन्तेन समस्यते, तत्र राज्ञः पुरुषः इति उदाहरणं प्रसिद्धमेव। तदुत्तरं तत्र षष्ठी समासे तावत् निषेधाः अपि केचन उक्ताः। तत्र निषेधकार्याणि यानि वर्तन्ते तत्र प्रतिपदविधाना षष्ठी न समस्यते, न याजकादिभिश्च इदं याजकादिभिश्च इत्यादि सूत्रैः तत्र षष्ठी समासस्य निषेधः वर्तते। एवमेव कर्मणि च इति सूत्रेण कर्मणि इत्युच्चार्य या षष्ठी विहिता सापि न समस्यते। तत्र उदाहरणानि च सर्वाणि उक्तानि। अनया रीत्या क्रमेण षष्ठी समासं विधाय तत्र पुनः षष्ठी समासस्य निषेधांशः कः भवति तत्सर्वं प्रतिपाद्य सप्तमी समास विषयं प्रति अस्माभिः आगतं। तत्र सप्तमी तत्पुरुषः यः विधीयते तत्र प्रथमं सूत्रं भवति सप्तमी शोण्डैः। तत्र सप्तम्यन्तं शोण्डादिभिः समस्यते। अक्षशोण्डः अक्षेषु शोण्डः अक्षशोण्डः नाम अक्षक्रीडायां कुशलः भवति, तदर्थे सः समासः विहितः। एवमेव गेहे शूरः गेहे नर्दी गेहे एव गर्जति बहिः न। एवमेव गेहे शूर गेहे एव शौर्यं प्रदर्शयति न तु बहिः। पात्रे समीतादयः एवमेव ध्वांशेण शेप इत्यादि स्थलेषु बहुत्र क्वचित् तावत् निन्दायां गम्यमानायां ते विशेषाः उक्ताः। अनया रीत्या समग्रस्यापि तत्पुरुषप्रकरणस्य नाम मुख्याः ये अंशाः भवन्ति तेषाम् अंशानां भवतां पुरतः उपस्थापनं कृतं। शुभं भूयात्।